अवधूत चिंतन श्री गुरुदेव दत्त श्री दत्त स्तोत्रम। परानंदमयो विष्णुर्हृत्स्थो वेद्योऽप्यतीन्द्रियः सदा संपूज्यते भक्तेर्भगवान् भक्तिभावनः। अचिन्त्यस्य कुतो ध्यानं कुटस्थावाहनं कुतः वासनं विश्वसंस्थस्य पद्यं पूतात्मना कुतः वानरघोरुक्रमस्याग्रं विष्णुराचमनं कुतः निर्मलस्य कुतः स्नानं क्व निरावरणिम्बरं स्वसूत्रस्य कुतः सूत्रं निर्मलस्य च लेपनं निस्तृशा सुमनोभिकिं किमक्लेद्यस्य प्लुपदा स्वप्रकाशस्य दीपकिं किं भक्ष्याद्यैर्जगद्भृतः किं देयं परितृप्तस्य विराजः क्व प्रदक्षिणा किमनन्तस्य नीतिभिः स्तौति को वागगोचरम् अन्तर्बहिः प्रपूर्णस्य कथमुद्वासनं भवेत् सर्वतोऽप्यसम्भाव्यो भाव्यते भक्तिभावना सेव्यसेवकभावेन भक्तेर्लीलानुविग्रहः तवेशातीन्द्रियस्यापि पारम्पर्याश्रुता तनुं प्रकल्प्याश्मादावर्चन्ति प्रार्चयैर्चां मनोमयीं कुलसुश्लोकगीतेन भगवन् दत्तजागृहि भक्तवत्सल सामीप्यं कुरो मे मानसार्चने।